भाषापाकः तृतीयः इत्यस्य अद्य पञ्चमः पाठः। येनाक्षरसमाम्नयमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सुबन्तचिन्तनम् इति प्रथमं प्रकरणम् अधीयमानम् अस्ति। तत्र 218 इति यावत् पाठाः अधीताः। अद्य अग्रे सरामः। अग्रे विद्यमानाः षट् अध्यायाः 219, 20, 21, 22, 23, 24 एते अध्यायाः अद्य अस्माभिः पठिष्यन्ते। सरलाः एव अध्यायाः, नथिंग कॉम्प्लेक्स इज देयर. इट विल बी अ वेरी स्मूथ क्लास टुडे. प्रारभामहे. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 19,200तमः पाठः धातुषु विद्यमानस्य वकार बकार भेदस्य विषये किञ्चित् अधिकं ज्ञापयति। अस्मिन् सन्दर्भे वस्तुतः भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके अपि अस्माभिः अध्ययनं कृतं। सः एव विषयः अत्र अग्रे किञ्चित् विस्तरेण अनुवर्तितः दृश्यते। धातुपाठे केचन धातवः वर्णभेदेन परिगणिताः सन्ति इति वयं जानीमः। क्षीवृ नो चेत् क्षीब्रु, पेवृ पेब्रु, अनेनैव प्रकारेण ईळ ईळ ईल इति अपि अस्ति। एते धातवः समानाः एव उत भिन्नाः इत्यस्मिन् विषये कश्चन विशिष्टः नियमः नास्ति। कुत्र वकारः एव भवेत्, कुत्र बकारः एव भवेत्, अस्मिन् विषये अपि प्राचीनैः ये प्रयोगाः कृताः तान् दृष्ट्वा एव तत्तत्स्थले निर्णयः करणीयः। इत्यस्मिन् विषये प्रक्रिया सर्वस्वम् इति कश्चन व्याकरणग्रन्थः, अस्मिन् ग्रन्थे इति सूत्रस्य व्याख्यानसमये इदं कारिकाद्वयं दृश्यते। सरलः अर्थः, रलयोः ऐक्यम् इच्छन्ति केचित् इत्याह वृत्तिकृत्. वृत्तिकृत इत्युक्ते काशिकाकारः। रकार लकारयोः ऐक्यं, धातवः समानाः एव इति केचित् इच्छन्ति इति काशिकाकारेण स्पष्टीकृतमस्ति। डलयोः उभयोः च आहुः अभेदं माधवादयः. अनेनैव प्रकारेण ड तथा ल एतयोः मध्ये अभेदः अस्ति। ब तथा व एतयोः मध्ये धातुलेखनसमये अभेदः अस्ति इति तत्र माधवादीनां चिन्तनम्। उदाहरणानि दत्तानि सन्ति। रेखा लेखा, जल जड, सो ल वर्सेस ड, बिंदु विंदु, सो ब वर्सेस व इति क्रमात् डलयोः उक्तिभेदः तु ळकारः न अक्षरान्तरम्. सो तत्र ळ इति यत् श्रूयते तदपि भिन्नम् अक्षरं नास्ति, लकारस्यैव नो चेत् कुत्रचित् डकारस्य भेदरूपेण तस्य ग्रहणं क्रियते। अस्मिन्नेव सन्दर्भे वाग्भटालङ्कारः इत्याख्ये ग्रन्थे एका कारिका दत्ता अस्ति। अयम् अलङ्कारविशिष्टः ग्रन्थः। अतः अत्र वकारबकारयोः डकारलकारयोः मध्ये यः भेदः सः यद्यपि स्वीक्रियते तथापि अलङ्कारशास्त्रे भेदः नास्ति इत्येव मन्यते इति अर्थः। किमुक्तमत्र अस्मिन् श्लोके? यमकश्लेषचित्रेषु बवयोः डलयोः न भित् नानुस्वारविसर्गौ च चित्रभङ्गाय सम्मतौ. अलङ्कारशास्त्रे यत्र अलङ्काराणाम् अध्ययनं क्रियते तत्र भिन्नाः अलङ्काराः पाठिताः सन्ति, भिन्नानां प्रकाराणां काव्यानि पाठितानि सन्ति। चित्रकाव्यम् इति कश्चन प्रकारः अस्ति। श्लेषालङ्कारः बहुभिः ज्ञायते, यमकः तु सुपरिचितः एव। एतेषाम् अलङ्काराणां चिन्तनसमये वर्णस्य भेदः बकार वकारयोः मध्ये अस्ति चेत्, डकार लकारयोः मध्ये अस्ति चेत् नैव स्वीकर्तव्यः। सो यमकः इत्युक्ते किं? तत्र समानः वर्णः भवेत्. द सेम् लेटर हैज टू बी रिपीटेड 3 or 4 times and then we say it is a यमक. तत्र एकस्मिन् स्थले ड इति अस्ति, अपरस्मिन् स्थले ल इति अस्ति,
तर्हि तत्र यमकम् अस्ति इत्येव स्वीक्रियते। अलङ्कारशास्त्रस्य कृते ड अस्ति ल अस्ति तर्हि तयोः पार्थक्यं स्यात् इति चिन्तनं मास्तु। अनेनैव प्रकारेण अनुस्वार विसर्गौ च चित्रभङ्गाय न सम्मतौ न गणितौ. So if a certain alankara seems to be broken, the rule of that alankara seems to be broken because of a visarga or because of an anuswara, तत्र तादृशः अनुस्वारः नास्ति, तादृशः विसर्गः नास्ति, नो चेत् तेन विसर्गेण अनुस्वारेण वा तस्य नियमस्य भङ्गः न भवति इत्येव स्वीक्रियते। अतः टीकायां स्पष्टीकरणे अपि उच्यते यमकश्लेषचित्रेषु भवयोः डलयोः भित् इत्युक्ते भेदः न स्वीकर्तव्यः, अनुस्वार विसर्गौ चित्रभङ्गाय न सम्मतौ इत्युक्ते न गणितौ। यमकश्लेषचित्रादयः शब्दालङ्काराः, शब्दालङ्काराणां विषये तत्र वर्णस्य माहात्म्यम् अस्ति, अतः भवयोः भेदः डकारलकारयोः भेदः नास्ति इति अत्र आशयः। अत्र अलङ्कारशास्त्रे अपि अस्य भेदस्य विषये इदमुक्तं दृश्यते। किञ्च अग्रे दीनबन्धु झा इति कश्चन अर्वाचीनः वैयाकरणः, सो नाट् इवन् 100 years, 1955, अनेन बकारविवेकः इति कश्चन ग्रन्थः रचितः, स्माल् श्लोकात्मकः ग्रन्थः। अस्मिन् ग्रन्थे तेन किं कृतमस्ति, बकारादीनां वकारादीनां तथैव बकारान्तानां वकारान्तानां च धातूनां तत्र पृथक् गणनं कृतमस्ति, तेषां सङ्ग्रहः कृतः अस्ति, कुत्र बकारः भवेत् कुत्र वकारः भवेत् कुत्र उभयोः ग्रहणं स्वीक्रियते इति सर्वं भिन्नानां जनानां किं किं मतम् इति तत्र लघुरूपेण प्रतिपादितं वर्तते। So very simple karikas, the meaning is probably not required in details, but we can quickly go through it. केवलं धातूनां परिगणनमेव अस्ति। बुधि बाधि बन्धि केवल ओष्ठभवादिकाः। ओष्ठ इत्युक्ते ब, बकारस्य ओष्ठौ इति उच्चारणस्थानं, वकारस्य दन्तोष्ठम् इति उच्चारणस्थानम्। अतः ओष्ठ इति शब्दः बकारस्य कृते अत्र स्वीकृतः अस्ति, दन्तोष्ठ इति शब्दः अत्र वकारस्य कृते स्वीकृतः अस्ति। अतः आदौ ओष्ठ्यधातवः इत्युक्ते बकारघटिताः धातवः के तत्र आवलीरूपेण तेषां ग्रहणं क्रियते। ब्रुह ब्रूहि बहि बधि बुस बाह एंड सो ऑन। अनन्तरं तेन वकारघटिताः धातवः के तत्र दन्त्योष्ठ्यान्तास्तु ते स्मृताः। सो केचन धातवः बकारघटिताः, केचन धातवः वकारघटिताः इति तत्र तेन सर्वं विस्तरेण निर्दिष्टम् अस्ति। The actual entire book, I don't think it is available online. I was not able to get it. युष्माकं भाषापाकपुस्तके काश्चन कारिकाः एव दत्ताः सन्ति, एतासाम् अर्थः सरलः एव. It's basically list of all धातुस् that has been enumerated one after the other. So अत्र सर्वत्र कः आशयः इति चेत् कस्मिन् धातौ बकारः स्वीक्रियते कस्मिन् धातौ वकारः स्वीक्रियते, कुत्र उभयथा भेदः स्वीक्रियते इति सर्वं शिष्टप्रयोगं दृष्ट्वा संप्रदायं दृष्ट्वा पंडितानां प्रयोगान् दृष्ट्वा एव तत्र निर्णयः करणीयः। संप्रदायाच्च निर्णेयौ बकारौ द्विविधौ इत्युक्ते वकार बकार नो चेत् डकार लकार, एतयोः निर्णयः संप्रदायात् इत्युक्ते पंडिताः कथं तस्य ग्रहणं स्वीकरणं कुर्वन्ति तद् दृष्ट्वा करणीयः इति एव अत्र निर्णयः अन्ते दत्तः अस्ति। अत्रैव भवतां पुस्तके विद्यमानः 19,200तमः पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 20,200तमः पाठः मनोरमा इति शब्दस्य व्युत्पत्तिं स्पष्टीकरोति। तत्र सामान्यरूपेण कोशेषु शब्दकल्पद्रुमे वाचस्पत्ये मनोरमा इति शब्दः कथं निर्दिष्टः अस्ति इति चेत् मनांसि रमयति सा मनोरमा, द वन हू एंटरटेन्स द माइंड्स। तत्र मनः रमयति
नो चेत् बहुवचने मनांसि रमयति सा मनोरमा। मनस् इति उपपदं, रम इति धातुः, तत्र रमयति इति अस्ति, अतः णिच् प्रत्ययः, तदनन्तरं कर्मण्यण इति सूत्रेण अण प्रत्ययः, तदनन्तरं टाप् इति स्त्रीत्वे कृते मनोरमा इति शब्दः सिद्ध्यति। अत्र शब्दकल्पद्रुमस्य पृष्ठम् अपि दत्तमस्ति। मनोरम इत्यत्र मन णिच अण, अन्ते स्त्रियां टाप् इति टाप् प्रत्ययः क्रियते। एतद् बहुषु पुस्तकेषु दत्तमस्ति, परन्तु यैः किञ्चित् कृदन्तप्रकरणम् अधीतं तैः प्रायेण इदं चिन्तितं ज्ञातं स्यात् एतत् सर्वं सम्पूर्णरूपेण अनुचितमस्ति। किमर्थमिति चेत् अण इति प्रत्ययः यदा क्रियते तदा तत्र रम इति धातोः आदौ उपधावृद्धिः भवेत्. So rama will become rama when an ana pratyaya has to be added. So ana iti pratyayah kriyate chet rama ityasya rama iti bhavet. Tatra kathanchit rama iti svikriyate chedapi ana pratyayant shabdasya stritve vivakshite tiddhane iti sutrena meep iti pratyayah vidhiyate. अतः मनोरमी नो चेत् मनोरामी इति रूपं स्यात्, मनोरमा इति रूपं न भवेत्। अतः व्याकरणरूपेण अयं विषयः कथञ्चित् यथा कोशेषु दत्तः उपस्थापितः वर्तते तथैव तस्य ग्रहणं स्वीकारः करणीयः चेत् व्याकरणरूपेण कश्चन दोषः आगच्छति। अस्मिन् सन्दर्भे प्रौढमनोरमा इति भट्टोजीदीक्षितेनैव विरचितः ग्रन्थः प्रौढमनोरमा, तस्य ग्रन्थस्य नाम्नि एव मनोरमा इति शब्दः विद्यते। तस्य ग्रन्थस्य व्याख्यानेषु किञ्चित् चिन्तनं कृतं दृश्यते। तत्र आदौ तत्र कः निर्णयः अस्ति तत् पश्यामः, तदनन्तरं ग्रन्थे किं लिखितमस्ति तदपि वदामि। तत्र मनोरमा इति शब्दः यदि अणप्रत्ययस्य आधारेण नैव भवितुम् अर्हति, नैव सिद्ध्यति, तर्हि तत्र कथं तस्य सिद्धिः करणीया इति चेत् नन्दिग्रहिपचादिभ्यो लुणिन्यचः। Now all of us know this सूत्रम्। अस्मिन् सूत्रे विद्यमानः पचादिगणः आकृतिगणः अस्ति। सर्वधातुभ्यः अज् विधिः इति किञ्चित् वार्तिकं तत्र पाठ्यते, अतः अच् प्रत्ययः सर्वेभ्यः धातुभ्यः भवति इति तत्र आशयः अस्ति। एतं वार्तिकम् एव स्वीकृत्य रम प्लस् णिच अस्मात् धातोः अच् प्रत्ययः क्रियते। आदौ तत्र मनस् इति नास्ति, केवलं रम प्लस् णिच, अत्र अच् प्रत्यये कृते रमयति सा रमा। सो रम प्लस् अच् प्लस् टाप इति रमा इति सिद्ध्यति। सो द वन हु एंटरटेन्स इज रमा, रमयति सा रमा इति एकेन प्रकारेण रमा शब्दः सिद्ध्यति। नो चेत् तत्र अन्या अपि काचित् पद्धतिः वर्तते। मूलविभुजादिः इति कश्चन धातूनां गणः अस्ति। अस्य गणस्य धातूनां विषये क इति प्रत्ययः भवति इति किञ्चित् वार्तिकं पाठ्यते। मूलविभुजादिभ्यः क प्रत्ययः इष्यते। So anybody who has systematically studied Krudanta Prakaranam will know all these things already. परन्तु अत्र सन्दर्भः अस्ति अतः वदामि। मूलविभुजादिगणस्य धातुभ्यः क इति प्रत्ययः तत्र इष्यते, अतः अस्मिन् मूलविभुजादिगणे रम प्लस् णिच इति धातोः ग्रहणं कृत्वा अस्मात् धातोः क इति प्रत्यये कृते अपि तदनन्तरं टाप् प्रत्यये कृते रमा इति शब्दः सिद्ध्यति। अनेन प्रकारेण रमा इति शब्दे कृते तदनन्तरं मनसां रमा। सो रमा इत्युक्ते द वन हु एंटरटेन्स, whom the minds. So manasam rama, just like the we say odanasya pachakaha, in the same way manasam rama इति षष्ठी तत्पुरुष समासेन मनोरमा इति शब्दः सिद्ध्यति। अनेन प्रकारेण अत्र द्वौ सोपानौ भवतः, देयर आर टू स्टेप्स, वृत्तिद्वयस्य आश्रयः स्वीक्रियते। आदौ कृद्वृत्तिः, तदनन्तरं समासवृत्तिः। अनेन प्रकारेण वृत्तिद्वयस्य आश्रयं स्वीकृत्य मनोरमा इति शब्दः सिद्ध्यति।
अस्मिन् सन्दर्भे भाषापाकः द्वितीयः इत्यस्य अध्ययनसमये अपि अस्माभिः किञ्चित् दृष्टं वृत्तिद्वयस्य अपेक्षया एकया वृत्त्या एव यदि रूपस्य सिद्धिः सम्भवति तर्हि सः मार्गः श्रेयान् अस्ति, तस्यैव ग्रहणं कर्तव्यम् इति आशयः। अतः रम प्लस णिच इत्यस्मात् धातोः कर्मण्यण इति सूत्रेण अण् प्रत्यये प्राप्ते तस्य अपवादरूपेण अच् इति प्रत्ययः पण्डितैः स्वीक्रियते। प्रक्रियायां णिच इत्यस्य लोपः भवति, मनस् प्लस रम प्लस अच तदनन्तरं टाप् प्रत्ययं कृत्वा मनोरमा इति शब्दः सिद्ध्यति। अनेन प्रकारेण अत्र कृद्वृत्तिः इति एका एव वृत्तिः, तत्र उपपदसमासः भवति इति भिन्नं, परन्तु सः भिन्नवृत्तिरूपेण न स्वीक्रियते, केवलं कृद्वृत्तिः एव मुख्यरूपेण अस्ति। अनेन प्रकारेण एकया वृत्त्या अत्र मनोरमा इति शब्दः सिद्ध्यति। अस्मिन्नेव सन्दर्भे प्रौढमनोरमायाः व्याख्याने लघुशब्दरत्नम् इति व्याख्यानम्, अस्मिन् व्याख्याने इयमेव व्युत्पत्तिः दत्ता दृश्यते, प्रौढानां मनः रमयति। सो दिस् इस् अ सिंगल वृत्ति इति अर्थिकां मनोरमाम् इति तत्र लघुशब्दरत्ने हरिदीक्षितैः निर्देशः कृतः अस्ति। अस्य लघुशब्दरत्नस्यैव व्याख्यानं भैरवी। सो लेट मी स्टेप बैक, अंडरस्टैंड द चेन। आदौ किमस्ति? अष्टाध्यायी। अष्टाध्याय्याः व्याख्यानं सिद्धान्तकौमुदी, सिद्धान्तकौमुद्याः व्याख्यानं प्रौढमनोरमा, तत्र मनोरमा इति शब्दः दृश्यते। प्रौढमनोरमायाः व्याख्यानं लघुशब्दरत्नं, तत्र मनोरमा इति शब्दस्य स्पष्टीकरणं दत्तमस्ति। लघुशब्दरत्नस्य व्याख्यानं भैरवी। So 5 levels of Vyakhyanas one after the other. Look at the tradition and look at how extensively people have studied the granthas. So अस्मिन् भैरवी इत्यस्मिन् ग्रन्थे लघुशब्दरत्ने विद्यमानः अयं मनोरमा इति शब्दः, तस्य व्युत्पत्तिः च अग्रे स्पष्टीकृता दृश्यते। तत्र भैरवी इत्यस्मिन् ग्रन्थे किमुक्तमस्ति? प्रौढानां मनांसि प्रौढमनांसि रमयति सा प्रौढमनोरमा इति यदि वदामः तर्हि तत्र कः दोषः आगच्छति? कर्मण्यण इति अण् प्राप्ते, टिड्ढाण इति नीप् प्रत्यये प्राप्ते तत्र मनोरमी मनोरामी वा इति रूपं भवेत्। अतः अत्र अन्यः पन्थाः अन्यः मार्गः स्वीक्रियते। तत्र मार्गद्वयम् अस्माभिः दृष्टं। गंगाधर इति शब्दस्य व्युत्पत्तिः कथं दीयते? आदौ धरति इति धरः, गंगायाः धरः गंगाधरः इति सोपानद्वयेन अस्य व्युत्पत्तिः दीयते। अनेनैव प्रकारेण मनोरमा इत्यस्य अपि सोपानद्वयेन वृत्तिः भवितुम् अर्हति इति अत्र आदौ उक्तमस्ति। पचादित्वस्य नो चेत् मूलविभुजादित्वस्य कल्पनेन रमयति इति रमा, सो कृद्वृत्ति, प्रौढमनसां रमा, तत्र समासवृत्ति इति सूचितं। केचन वैयाकरणाः एतादृशं स्वीकुर्वन्ति इति तत्र एकः पक्षः। परन्तु अत्र कः दोषः? वृत्तिद्वयस्य आश्रयणं भवति। दोषः इति नास्ति, परन्तु यदि एकया वृत्त्या एव तत्र रूपसिद्धिः सम्भवति तर्हि वृत्तिद्वयस्य आश्रयणं गौरवाय भवति, न स्वीकर्तव्यम् इति चिन्तनम्। अतः तत्र द्वितीयः मार्गः अग्रे उक्तः अस्ति। वस्तुतस्तु यदि रमयतेः पचादित्वादि कल्प्यते तदा प्राप्तस्यापि कर्मण्यण इत्यस्य पचादिभ्यः अच इत्यादिना बाधे नीबभावः, नी प्रत्ययस्य अभावः प्रौढमनांसि रमयति इति केवलम् अच् प्रत्ययं कृत्वा एव अत्र विग्रहः अवश्यं सम्भवति। अनेन प्रकारेण अत्र मनोरमा इति शब्दस्य आदौ वृत्तिद्वयस्य आश्रयणेन व्युत्पत्तिः, तदनन्तरं च एकया वृत्त्या केवलं कृद्वृत्त्या एव अण् प्रत्ययस्य अपवादस्वरूपः अच् प्रत्ययः स्वीक्रियते चेद् तत्र व्युत्पत्तिः। अनेन प्रकारेण
द्वाभ्यां प्रकाराभ्याम् अत्र व्युत्पत्तिः दत्ता वर्तते। अत्रैव भवतां पुस्तके विद्यमानः 20+200तमः पाठः समाप्तः। भाषापाकः तृतीयः। अस्मिन् पुस्तके विद्यमानः 21+200तमः पाठः जनार्दन इति शब्दस्य व्युत्पत्तिं, नो चेत् व्युत्पत्तिः, मल्टिपल ऑफ देम आर देयर, व्युत्पत्तिः स्पष्टीकरोति। तत्र जनार्दन इति शब्दः कथं मूलरूपेण सिद्ध्यति इति चेत् तत्र अर्ध इति धातुः अस्ति। चुरादिगणे अर्धहिंसायाम् इति धातुः वर्तते। टु किल, टु डिस्ट्रॉय, टु हर्ट, टु कॉज प्रॉब्लम्स इति आशयः। अस्मात् धातोः नन्दिग्रहीपचादिभ्यो ल्युडिन्यचः इति सूत्रेण ल्यु इति प्रत्ययः भवति। ल्यु इत्यस्य दृश्यरूपम् अस्ति अन इति। सो नन्दिग्रहीपचादिभ्यो ल्युडिन्यचः इत्यस्मिन् सूत्रे नन्द्यादिगणः यः विद्यते अस्मिन् गणे अर्ध इति धातुः अस्ति। अतः अर्ध इति धातोः णिच् प्रत्यये कृते तत्र अग्रे ल्यु इति प्रत्यये कृते जनार्दन इति रूपं सिद्ध्यति। अत्र काशिकायाम् अपि द्रष्टुं शक्यते। अत्र जनार्दन इति शब्दः काशिकाकारेण अपि निर्दिष्टः अस्ति। So this is a standard vyutpatti that everybody teaches. Jana plus ardha plus nica plus lyu becomes janardana. कहा अर्थः? जनम अर्दयति, जनम पीडयति, जनम हिनस्ति। हिनस्ति इत्युक्ते हिंस इति धातोः रूपं। क्षोभयति, त्रासयति, नाशयति, सः जनार्दनः। इदानीं जनम अर्दयति इत्युक्ते किम्? Janardana is Vishnu. How can he, give पीड़ा to human beings? So janam ardayati इत्यस्य वाक्यस्य कः अर्थः? अस्मिन् सन्दर्भे तत्र अस्याः एव व्युत्पत्तेः बहवः भिन्नाः पञ्चशाः अर्थाः दत्ताः सन्ति। तत्र सर्वप्रथमं समुद्रे विद्यमानाः जन इति नामकाः ये असुराः तान् अर्दयति सः जनार्दनः। नो चेत् दुष्टजनान् इत्युक्ते भक्तानां ये द्वेषं कुर्वन्ति तादृशाः ये भक्तद्वेषिणः दुष्टजनाः तान् अर्दयति सः जनार्दनः। तत्र भक्तविद्वेषिणां तूर्णम् अर्दनाथी जनार्दनः इति काचित् उक्तिः अपि अस्य समर्थनार्थं विद्यते। नो चेत् सर्वान् जनान् अर्दयति। शीत उष्ण सुख दुःख संपद विपदादि द्वन्द्वैः। So everybody's life has ups and downs. So एतैः द्वन्द्वैः अर्दयति सः जनार्दनः। नो चेत् हररूपेण संहारं कृत्वा सर्वान् जनान् अर्दयति इति जनार्दनः। So if you see, there is no limit. It's all imagination that is going on. The original vyutpatti is the same. Jana plus ardha plus nica plus lyu is janardana. तत्र जनम अर्दयति इत्यस्य के अर्थाः इत्यस्मिन् विषये अग्रे विवरणं कृतमस्ति। नो चेत् दुर्जनान् अर्दयति इति जनार्दनः इति भिन्नैः प्रकारैः अत्र व्युत्पत्तिः दीयते। देयर इज वन मोर वेरी इंटरेस्टिंग वे। जन इत्यस्य अन्यः अर्थः जन्म इति अस्ति। जनि प्रादुर्भावे इत्यस्मात् धातोः घञ् प्रत्यये कृते जननम बर्थ इत्यस्मिन् अर्थे जन इति शब्दः सिद्ध्यति। दैट जनम अर्दयति। सो जन्म एव अर्दयति, जन्मनः एव नाशं करोति, मुक्तिं प्रददाति, सः अपि जनार्दनः। अनेन प्रकारेण जनम अर्दयति इति एकमेव वाक्यं स्वीकृत्य तस्य भिन्नाः अर्थाः वैयाकरणैः स्वीक्रियन्ते। किञ्च अन्येनापि केनचित् प्रकारेण तत्र व्युत्पत्तिः दत्ता दृश्यते। अर्ध इति भिन्नः अपि धातुः धातुपाठे वर्तते। अर्धहिंसायाम् इति तु अस्ति एव, अस्माभिः इदानीं दृष्टः। अर्धगतौ टु गो
याचने टू बेग इत्यस्मिन् अर्थे अपि भ्वादिगणे कश्चन अर्धधातुः अस्ति। अतः अर्धगतौ याचने इत्यस्य धातोः आधारेण अपि तत्र भिन्नैः प्रकारैः व्युत्पत्तिः भवितुम् अर्हति। So you can also extend your imagination over here. So janan prati rakshanartham gacchati. The one who runs towards his bhaktas for protecting them. Janan rakshanartham prapnoti. Tesham palakatvam swikaroti. Saha janardanaha. So essentially jana plus arda ityasya kathanchit अन्वयः करणीयः। अनेनैव प्रकारेण दुर्जनान् नरकं गमयति, the one who throws durjanas into the narak, सः जनार्दनः। सर्वत्र जन प्लस अर्ध प्लस ल्यु इत्येव तत्र प्रक्रियायां भेदः नास्ति। अग्रे ल्युट् प्रत्ययस्य आधारेण कृत्यल्युटो बहुलम् इति सूत्रेण कर्मणि ल्युट् प्रत्यये कृते अपि काचित् व्युत्पत्तिः दीयते। जनैः अर्ध्यते, अत्र अर्धयाचने इति अर्थः स्वीक्रियते। सो द वन हू इज बेग्ड बाय द पीपल फॉर वॉट एवर मटीरियलिस्टिक एंड नॉन मटीरियलिस्टिक कॉजेस, सो जनैः अर्ध्यते जनैः याच्यते सः जनार्दनः। अनेन प्रकारेण अर्धहिंसायां तथा च अर्धगतौ अर्धयाचने सर्वैः धातुभिः सह जनार्दन इति शब्दस्य व्युत्पत्तिः अवश्यं संभवति। नॉट इवन दैट, तत्र जनार्दन इति शब्दे जन इति एकः धातुः, अर्ध इति अपरः धातुः इति धातुद्वयस्य आधारेण अपि वृत्तिः संभवति। So as I mentioned, sky is the limit for the imagination over here. जनि प्रादुर्भावे इति दिवादिगणस्य धातुः, अर्धहिंसायाम् इति चुरादिगणस्य धातुः, एतयोः एकत्रीकरणं कृत्वा एतयोः अर्थयोः एकत्रीकरणं कृत्वा अत्र व्युत्पत्तिः संभवति। So people might have easily guessed, जनि प्रादुर्भावे is to give birth, अर्धहिंसायाम् is to destroy. So जनयति सः जनः, अर्दयति सः अर्दनः। So जनयति is ब्रह्मस्वरूपः ईश्वरः, अर्दयति सः अर्दनः शिवस्वरूपः ईश्वरः। अतः अत्र जनः इत्यस्य अर्थः ब्रह्मस्वरूपः ईश्वरः, अर्दन इत्यस्य अर्थः शिवस्वरूपः ईश्वरः, तदनन्तरं जनश्च अर्दनश्च, the one who himself is Brahmarupa and Shivarupa both. Very beautiful. जनश्च अर्दनश्च सः जनार्दनः, ब्रह्मरूपः शिवरूपः, सः एव निर्माति, सः एव पालयति, सः एव संहरति। अनेन प्रकारेण धातुद्वयस्य आधारेण अत्र जनार्दन इति शब्दस्य व्युत्पत्तिः अवश्यं संभवति। इत्थम् अस्मिन् पाठे जनार्दन इति शब्दं स्वीकृत्य अर्धहिंसायाम्, अर्धगतौ, अर्धयाचने इति त्रिभिः धातुभिः सह तथा च जनि प्रादुर्भावे अर्धहिंसायाम् एतयोः युगपत् प्रयोगं कृत्वा इति भिन्नैः प्रकारैः जनार्दन इति शब्दस्य व्युत्पत्तिः दत्ता अस्ति। अत्रैव भवतां पुस्तके विद्यमानः 21+200तमः पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 22+200तमः पाठः अनुकंपा इत्यस्मिन् अर्थे भिन्नाः तद्धितप्रत्ययाः कथं विधीयन्ते इत्यस्मिन् विषये किञ्चित् विवृणोति। तत्र अनुकंपा means compassion, sympathy, pity. So anukampa ityasmin arthe, the object, the person who is obtaining that sympathy, no chet the sadhanam, the instrument of sympathy, etayoho arthayoho,
भिन्नाः प्रत्ययाः तद्धितप्रकरणे उक्ताः सन्ति. सो 5376 अनुकम्पायाम् इति सूत्रमस्ति, 5378 इति अस्ति, 5379 इति अस्ति. तत्र अनुकम्पां प्राप्तः देवदत्तः, देवदत्ता who has received sympathy from others, एतादृशम् अर्थं दर्शयितुं देवदत्त इत्यस्मादेव शब्दात् भिन्नाः प्रत्ययाः तत्र तद्धितप्रकरणे पाठिताः सन्ति. तत्र सूत्राणाम् आवली तथा तैः सह प्रत्ययस्य नाम इत्येव आवश्यकं, सूत्राणाम् अर्थः नावश्यकः. तत्र अनुकम्पायाम् इति सूत्रमस्ति, तेन क इति प्रत्ययः दीयते. बहुवचः मनुष्यनाम्नः ठज्वा इति अन्यत् सूत्रमस्ति, तेन ठच् इति प्रत्ययः दीयते. ठच् इत्यस्य इक इति परिवर्तनं भवति, ठस्येकः. अग्रिमं सूत्रं घनिलचौ च अनेन घन इति प्रत्ययः दीयते, तस्य इय इति परिवर्तनं भवति. इलच् इति प्रत्ययः दीयते, तस्य इल इति दृश्यरूपम्. अनेन प्रकारेण चत्वारः प्रत्ययाः एकस्मिन्नेव प्रकरणे क्रमेण दत्ताः सन्ति. क इति अस्ति, ठच दैट इज इक इति अस्ति, घन इति अस्ति, इलच् इति अस्ति. एते प्रत्ययाः देवदत्त इत्यस्मात् शब्दात् कथं प्रयुज्यन्ते इत्यस्मिन् विषये तत्र कश्चन नियमः वर्तते. So it is not a simple keep the prakriti and keep the pratyaya and join kind of business. तत्र कश्चन विशेषः नियमः वर्तते, सः एव अस्मिन्नेव प्रकरणे अग्रे पाठितः अस्ति. So in the same sequence he gives a few more pratyayas. तदनन्तरं 5383 इत्यत्र ठाजादावूर्ध्वं द्वितीयादचः इति किञ्चन सूत्रं पाठ्यते. अस्य सूत्रस्य सम्पूर्णम् अध्ययनं नापेक्ष्यते, केवलम् अस्मिन् सन्दर्भे in the context of anukampa, whatever is the meaning of this sutram, I will quickly clarify. तत्र अस्य सूत्रस्य कः अर्थः इति चेत्, अनुकम्पायां गम्यमानायां यत्र ठच घन तथा इलच, so not the k, remaining three, ठच घन तथा इलच इति प्रत्ययाः विधीयन्ते, तत्र किं भवति, या कापि प्रकृतिः अस्ति, whatever is the word, तस्मिन् शब्दे विद्यमानः द्वितीयः स्वरः तस्माद् अनन्तरं विद्यमानः खण्डः लुप्यते. सो देवदत्त इति शब्दः अस्ति, अस्मिन् शब्दे द्वितीयः स्वरः कः इति चेत् वकारोत्तरः अकारः, तस्य अकारस्य अनन्तरं यत्किमपि विद्यते इत्युक्ते द एंटायर फ्रैगमेंट दत्त, तस्य लोपः भवति. अतः देवदत्त प्लस ठच इत्यत्र देव इत्येव अवशिष्यते, दत्त इत्यस्य लोपः भवति. देव प्लस इक, सो दिस ठच इज एक्चुअली इक, अग्रे प्रक्रियां कृत्वा देविक इति सिद्ध्यति. अतः अनुकंपितः देवदत्तः, देवदत्त who has obtained the compassion, who has obtained sympathy इत्यस्य निर्देशः कथं क्रियते इति चेत् देविक इति वदामः. नो चेत् द्वितीयः घन इति प्रत्ययः, तस्य दृश्यरूपम् इय इति अस्ति, सेम थिंग हैपेंस, वकारोत्तरः अकारः, तस्माद् अनन्तरं विद्यमानः खण्डः लुप्यते, देव प्लस इय देवीय. इलच् प्रत्ययस्य विषये अपि तथैव, देव प्लस इल देविल. क इति प्रत्ययः अस्ति, तस्य विषये अयं नियमः नास्ति, अतः देवदत्त प्लस क देवदत्तक, जस्ट द वर्णमेलनं हैपेंस. अनेन प्रकारेण अनुकंपां प्राप्तः देवदत्तः इत्यस्मिन् विषये इत्यस्य निर्देशार्थं चत्वारः शब्दाः भवन्ति, देविक, देवीय, देविल, देवदत्तक. तत्र त्रिषु स्थलेषु दत्त इति अंशः लुप्यते, केवलं देव इति अंशः अवशिष्यते. इति सर्वम् अस्मिन् सूत्रे सूत्रकारेण उक्तमस्ति. अस्मिन्नेव सूत्रे अग्रे अस्यैव सन्दर्भे वार्तिककारेण कानिचन वार्तिकानि अपि पाठितानि सन्ति. तत्र विद्यमानेषु
सर्वेषु वार्तिकेषु त्रीणि वार्तिकानि अत्र अस्माभिः द्रष्टव्यानि। तत्र सः आदौ वदति अनजादौ विभाषालोपः वक्तव्यः. So again, I don't want to go in the detailed discussion of the Vartikas, but I'll give you the meaning in the current context. So अनजादौ विभाषालोपः वक्तव्यः इत्यस्य वार्तिकस्य अस्मिन् सन्दर्भे कः अर्थः इति चेत् पूर्वं यत्किमपि अस्माभिः लोपस्य विषये उक्तं, केषां प्रत्ययानां विषये उक्तं, ठच् इति अस्ति, घन् इति अस्ति, इलच् इति अस्ति, एते सर्वे अजादिप्रत्ययः. क इति अजादिप्रत्ययः नास्ति, ककारादिप्रत्ययः. अयं लोपः यः अजादिप्रत्ययस्य विषये अस्माभिः कृतः, सः एव ककारादिप्रत्ययस्य विषये अपि भवितुम् अर्हति इति तस्य वार्तिकस्य अर्थः. पूर्वं निर्दिष्टं लोपकार्यं क इति प्रत्ययस्य विषये विकल्पेन भवति. सो अनुकम्पितः देवदत्तः इत्यत्र पुनरेकवारं दत्त इति अंशस्य लोपं कृत्वा देव प्लस क देवक इति भवितुम् अर्हति. Obviously this is optional, विकल्पेन भवति, पक्षे देवदत्तक इत्यपि सिद्ध्यति. The other three pratyayas, it was not optional, it is compulsory. So you have to say devika, deviya, devila. परन्तु अत्र क प्रत्ययस्य विषये अयं लोपः विकल्पेन भवति. अतः अनुकम्पितः देवदत्तः इत्यत्र देवक देवदत्तक उभयथा भवति इति प्रथमं वार्तिकम्. द्वितीयं वार्तिकमस्ति लोपं पूर्वपदस्य च. Whatever lopa we did for the datta amsha, instead of that, the same process will execute if deva part gets removed. पूर्वं निर्दिष्टं लोपकार्यं दत्त इति उत्तरपदस्य अपेक्षया देव इति पूर्वपदस्य विषये भवति. अतः अनुकम्पितः देवदत्तः इत्यत्र now same four प्रत्ययास्, परन्तु तत्र दत्त इत्यस्य स्थाने इदानीं देव इति अंशः लुप्यते पूर्वपदस्य विषये. सो देवदत्त प्लस ठच, दत्त प्लस इक दत्तिक, दत्त प्लस इय दत्तिय, दत्तिल दत्तक. अनेन प्रकारेण इतोपि चत्वारः शब्दाः अत्र पूर्वपदस्य लोपं कृत्वा सिद्ध्यन्ति. किञ्च तत्र तृतीयं वार्तिकं विनापि प्रत्ययेन पूर्वोत्तरयोः विकल्पेन लोपः. अनेन वार्तिकेन किमुच्यते? प्रत्ययः नास्ति चेदपि पूर्वपदस्य उत्तरपदस्य च लोपः अवश्यं संभवति. अतः केवलं देवदत्तः इति वदामश्चेत् तत्र दत्त इति अंशस्य लोपं कृत्वा देव इति वक्तुं शक्यते, नो चेत् देव इति अंशस्य लोपं कृत्वा दत्त इति वक्तुं शक्यते. अत्र अनुकम्पा इत्यपि सन्दर्भः नास्ति, केवलं देवदत्त इत्यस्य निर्देशार्थं. So this is what we do in today's world also. Like if you have a big name like say पार्थसारथी, तस्य निर्देशः रे पार्थ नो चेत् रे सारथे इति अस्माभिः क्रियते. सत्यभामा अस्ति चेत् रे सत्ये, रे भामे इति निर्देशः भवति. अनेनैव प्रकारेण देवदत्त इत्यस्य शॉर्ट फॉर्म यदि क्रियते तर्हि तत्र शास्त्रसम्मतिः अस्ति, तत्र व्याकरणे अपि तादृशं वार्तिकम् अस्ति इति अत्र निर्दिष्टम् अस्ति. अतः आहत्य समग्ररूपेण a simple word devadatta can be represented in 12 different ways. तत्र 12 पदानि सन्ति. क इति प्रत्ययः अस्ति, पूर्वपदस्य उत्तरपदस्य लोपे कृते दत्तक देवक, नो चेत् लोपस्य अभावे देवदत्तक. ठच् इति प्रत्ययः दत्तिक देविक, पूर्वपदस्य लोपः उत्तरपदस्य लोपः. एवमेव घन प्रत्ययस्य विषये दत्तीय देवीय, इलच् प्रत्ययस्य विषये दत्तिल देविल. प्रत्ययः नास्ति चेदपि विकल्पेन पूर्वोत्तरपदयोः लोपः, अतः दत्तः देवः नो चेत् देवदत्तः. अनेन प्रकारेण एकस्यैव मनुष्यस्य नाम्नः निर्देशार्थं 12 भिन्नाः विकल्पाः वर्तन्ते. एतत् सर्वं सिद्धान्तकौमुद्यामपि निर्दिष्टमस्ति. So in Siddhanta Kaumudi, Thajada Urdhvam, the same sutram which we saw earlier, tasya vivarana samaye
एते सर्वेऽपि विकल्पाः परिगणिताः वर्तन्ते। देविकः, देवीयः, देविलः, देवदत्तकः, देवकः, दत्तिकः, दत्तियः, दत्तिलः, दत्तकः, दत्तः, देवः, देवदत्तः इति सर्वेऽपि विकल्पाः तत्र निर्दिष्टाः परिगणिताः वर्तन्ते। अनेनैव प्रकारेण अस्मिन् पाठे एकस्यैव देवदत्त इति शब्दस्य विषये बहवः विकल्पाः सन्ति। अनेनैव प्रकारेण यज्ञदत्त इत्यस्य विषये अपि अवश्यम् अस्ति इति सर्वम् अस्माभिः ज्ञेयम्। अत्रैव भवतां पुस्तके विद्यमानः 22,200तमः पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 23,200तमः पाठः कतिपय इति शब्दस्य समासे प्रयोगः कथं भवति इत्यस्मिन् विषये किञ्चित् विवृणोति। तत्र कतिपय कः अर्थः? सेव्रल्, सम् इति अर्थः। कतिपय इति शब्दः वस्तुतः सर्वनामसंज्ञकः नास्ति, परन्तु केवलं प्रथमा बहुवचनस्य रूपे प्रथमचरमतयाल्पार्ध कतिपयनेमाश्च इति सूत्रेण तस्य विकल्पेन सर्वनामसंज्ञा भवति। अतः कतिपयाः नो चेत् सर्वशब्दवत् कतिपये इति रूपद्वयं भवितुम् अर्हति। अयं विषयः पूर्वेस्मिन् भाषापाकपुस्तके पाठितः आसीत्। तत्र अस्यैव शब्दस्य इत्युक्ते कतिपय इति शब्दस्य समासे कथं प्रयोगः भवति इत्यस्मिन् विषये अत्र किञ्चित् विस्तरेण चिन्तनं कृतम् अस्ति, विवरणं दत्तम् अस्ति। तत्र समासप्रकरणे द्वितीयाध्यायस्य प्रथमे पादे इदं सूत्रं वर्तते। इट्स् अ प्रेटी लाङ्ग् सूत्रं। पोटा युवति स्तोक कतिपय, पोटा युवति स्तोक कतिपय गृष्टिधेनुवशा बेहद्बष्कयणी प्रवक्तृश्रोत्रियाध्यापक धूर्तैर्जातिः। इट्स् अ लिस्ट ऑफ वर्ड्स, शब्दानाम् आवली अस्ति। पोटा, युवती, स्तोक, कतिपय, गृष्टि एंड सो ऑन। एते सर्वे शब्दाः जातिवाचक शब्देन सह समस्यन्ते। अ जातिवाचक वर्ड, jati does not mean caste or brahmanic, kshatriya and so on. We will not go in the details, but padarthvachakah shabdah iti samanyah arthah. Any word that indicates an object. So padarthvachakah shabdah asti chet asya shabdasya katipaya ityanena samasah bhavati. So basically you want to say several grains or several books or several glasses of buttermilk. सो अनेन प्रकारेण कतिपय इति शब्दस्य पदार्थवाचक शब्देन समासः भवति। तत्र प्रक्रियायाम् इदानीं समासस्य विषये किञ्चित् विवृणोमि। प्रायेण केचन जनाः अस्मिन् विषये जानन्ति, परन्तु सर्वेषां कृते किञ्चित् वदामि। यत्र समासः भवति तत्र समस्तपदे पूर्वं किं पदं भवेत्, उत्तरम् इत्युक्ते अनन्तरं किं पदं भवेत्, तस्य विषये नियमाः सन्ति, तस्य विषये सूत्राणि सन्ति। सो फॉर एग्जांपल सीतायाः पतिः इत्यत्र सीतापतिः इति भवति, परन्तु पतिः सीतायाः इति वदामः चेदपि सीतापतिः इत्येव भवति। जस्ट बिकॉज योर ऑर्डर ऑफ द वर्ड्स इन द सेंटेंस इज रिवर्स्ड, द समास डजंट गेट रिवर्स्ड। रामः च लक्ष्मणः च रामलक्ष्मणौ इति भवति, लक्ष्मणः च रामः च अपि रामलक्ष्मणौ इत्येव भवति। अतः मूलवाक्ये शब्दानां यः कोऽपि क्रमः भवेत्, समासे शब्दानां कथं क्रमः भवेत् इत्यस्मिन् विषये तत्र नियमाः सन्ति। पाणिनिना सूत्राणि तत्र रचितानि वर्तन्ते। तत्र समासे यत् किमपि पदं पूर्वं विद्यते, द फर्स्ट ऑफ द टू, तस्य निर्देशार्थं पाणिनिः पूर्वनिपातः इति शब्दं प्रयुङ्क्ते। पूर्वनिपात इत्युक्ते पूर्वम् आगच्छति। अनेनैव प्रकारेण परनिपात इत्युक्ते अनन्तरम् आगच्छति।
सो अजाद्यन्तम् अल्पाच्तरम् इति बहूनि सूत्राणि तत्र वर्तन्ते, यैः समासे पूर्वनिपातः कस्य पदस्य परनिपातः कस्य पदस्य इत्यस्य विवरणं कृतमस्ति। तत्र अस्य सूत्रस्य विषये प्रथमानिर्दिष्टं समासोपसर्जनमिति सूत्रेण उपसर्जनसंज्ञा भवति इति किञ्चित् शास्त्रविषयः अस्ति, त्यजामः। परन्तु उपसर्जनं पूर्वम् इति सूत्रेण तत्र अस्य समासस्य विषये किमुच्यते इति चेत् जातिवाचकशब्दस्य नित्यं पूर्वनिपातः भवति। अतः कतिपय इति शब्दस्य जातिवाचकशब्देन यत्र समासः क्रियते तत्र जातिवाचकशब्दः समासे आदौ आगच्छति। सो कतिपयम् उदश्वित्, सम अमाउंट ऑफ बटर मिल्क, कतिपयम् उदश्वित् इत्यत्र कतिपयोदश्वित् इति न भवति, उदश्वित् कतिपयम् इति भवति। उदश्वित् विल कम फर्स्ट irrespective of where it occurs in the sentence. So उदश्वित् कतिपयम् इति भवति। अनेनैव प्रकारेण कतिपयं धनं धनकतिपयम् इति भिन्नाः प्रयोगाः सम्भवन्ति। अतः कतिपय इति शब्दः समासे नित्यम् उत्तरपदरूपेण विधीयते, जातिवाचकः शब्दः पूर्वपदरूपेण विधीयते इति आशयः। नव ऑब्वियसली सर्वत्र समासः भवेत् इति न आवश्यकं, पृथग् रूपेण अपि प्रयोगः अस्ति, तस्यापि उदाहरणानि सन्ति। सो शिशुपालवधे कतिपयैः ग्रथितस्य, सो वर्णैः कतिपयैः ग्रथितस्य इति प्रयोगः अस्ति। रसगंगाधरे कतिपये सहृदयधुरिणः, सो कतिपये इति बहुवचनं, प्रथमा बहुवचनं प्रयुक्तमस्ति। उत्तररामचरिते अपि कतिपये इति शब्दः दृश्यते। सो पृथग् रूपेण अपि प्रयोगः अवश्यं सम्भवति, परन्तु समासः अस्ति चेत् तत्र समासे उत्तरपदरूपेण कतिपय इति शब्दः भवेत् इति अत्र व्याकरणनियमः। इति उक्ते बहुषु स्थलेषु साहित्ये कतिपय इति शब्दः पूर्वपदरूपेण अपि प्रयुक्तः दृश्यते। सो तत्र मेघदूते अस्ति सम्पत्स्यन्ते कतिपय दिनस्थायि हंसाः। तत्र कतिपय दिन इत्यत्र वस्तुतः दिन कतिपय इति भवेत्, सेवरल डेज, परन्तु तत्र कतिपय दिन इति कृतमस्ति। कतिपय सुरस्वाम्ये इत्यत्र कतिपय इत्यस्य पूर्वनिपातः दृश्यते। भर्तृहरिणा वैराग्यशतके अयं प्रयोगः कृतः अस्ति। कतिपय कुसुमोद्गमः, सो कुसुम कतिपय इति नास्ति, कतिपय कुसुमोद्गमः, सेवरल फ्लावर्स, कतिपय इति शब्दस्य पूर्वनिपातः अस्ति। व्याकरणस्य नियमः किं ब्रूते, कतिपय इति शब्दस्य परनिपातः भवेत्। किमर्थं, जातिवाचकशब्दस्य पूर्वनिपातः भवति अतः। परन्तु प्रयोगे कतिपय इति शब्दस्यापि पूर्वनिपातः भवति इति अस्माभिः दृश्यते, प्रयोगैः तत् सिद्धं भवति। तत् कथमिति चेत् मेघदूते कतिपय दिन इति यः प्रयोगः अस्ति तस्य विद्युल्लता इत्याख्यां टीकायां किञ्चित् विवरणं कृतं दृश्यते। पोटा युवति स्तोक कतिपय इत्यादि सूत्रेण समासे कतिपय शब्दस्य उत्तरपद इत्युक्ते परनिपात विधानात् दिन कतिपय इति भवेत्। दिन कतिपय इति वक्तव्ये प्रायिकत्वात् न उक्तं। that rule is applicable most of the time but not always. बहुलं तस्य प्रयोगः भवति। now this is obviously a not acceptable explanation, backdoor, परन्तु प्रयोगशरणाः वैयाकरणाः इत्येव वदामः। तत्र शिष्टैः तादृशः प्रयोगः कृतः दृश्यते। अग्रे तेन सह एव विषयः उक्तः अस्ति, कतिपय सुरस्वाम्ये इति हरिवचनात्। हरि इत्युक्ते भर्तृहरि, भर्तृहरिणा वैराग्यशतके कतिपय सुरस्वाम्ये इति प्रयोगे कतिपय इति शब्दस्य पूर्वनिपातः कृतः अस्ति। सो व्हेन अ स्कॉलर लाइक भर्तृहरि कैन डू दिस, अस्माभिः अपि एतादृशः प्रयोगः स्वीकर्तुं शक्यते इति तत्र विद्युल्लता टीकायां निर्देशः कृतः अस्ति। अस्यैव मेघदूतस्य सुबोध इत्याख्या अन्या टीका अस्ति। अस्यां टीकायां राजदन्त्यादिषु परम् इत्यनेन राजदन्त्यादित्वात् अस्य शब्दस्य साधुत्वं स्वीकृतमस्ति। राजदन्त्यादिषु परम् इति सूत्रेण केचन शब्दाः विशिष्टरूपेण पाठ्यन्ते, येषु कश्चन निपातः अस्माभिः स्वीकर्तव्यः। So it's like a ready-made list of words where a certain specific ordering has been already given to us.
सो इट्स लाइक अ कलेक्शन ऑफ एक्सेप्शन्स. तत्र अस्मिन्नेव गणे कतिपय इति शब्दस्य ग्रहणं कृत्वा तस्य पूर्वनिपातः भवितुम् अर्हति इति अत्र आशयः अस्ति. अस्मिन् सन्दर्भे वाचस्पत्यम् इत्यत्र कश्चन अन्यः विषयः अपि उच्यते. वाचस्पत्यम् इत्यत्र किमुच्यते? नाउ सी अंडरस्टैंड दिस. अत्र समासस्य विषये जातिवाचक इत्युक्ते ऑब्जेक्ट द्रव्य विशिष्टः शब्दः कथं समस्यते इति उक्तमस्ति. बुक्स, बटर मिल्क, धनम, दिनम एंड सो ऑन. तत्र वाचस्पत्यम् इत्यत्र अस्मिन् सन्दर्भे किमुच्यते? अद्रव्यवाची, a word that does not indicate an object. It may indicate a feeling or some state of mind or some situation and so on. तस्य शब्दस्य कतिपय शब्देन यदि समासः क्रियते तर्हि तत्र पंचमी नो चेत् तृतीया संभवति. समासे पंचमी विभक्त्याः अलुक् अपि कृतः दृश्यते. सो कतिपयेन मुक्तः, कतिपयात् वा मुक्तः इति तत्र प्रयोगः दृश्यते. सो मुक्त इति द्रव्यवाचकं नास्ति, जातिवाचकं नास्ति. इट्स नॉट एन ऑब्जेक्ट. सो तत्र मुक्त इति शब्दस्य विषये पोटा युवती इति सूत्रं न प्रयुज्यते. अत्र कतिपयेन मुक्तः, कतिपयात् वा मुक्तः इति पंचमी नो चेत् तृतीया प्रयोगे दृश्यते. समासः क्रियते चेत् पंचम्याः अलुक् कृतः दृश्यते. द्रव्यवाची शब्दः अस्ति चेत् समासः एव न भवति. सो तत्र तेन किमुक्तं? समासः एव न भवति. कतिपयेन विषेण मुक्तः इति केवलं तृतीयाः एव भवति, समासः न भवति. अतः वाचस्पत्यकारः द्रव्यभिन्नस्थलेषु पंचमी समासः, द्रव्यविषये समासः एव न भवति इति स्पष्टीकरोति. दिस इज कंप्लीटली ऑपोजिट. अस्माभिः बहुत्र प्रयोगे समासः दृष्टः. वाचस्पत्यकारेण किमुक्तं? समासः न भवति. अतः अत्र इदं मतं सार्वत्रिकं नास्ति, केवलं वाचस्पत्यकारस्यैव इदं मतम् इति किञ्चित् अत्र युष्माकं पुस्तके अग्रे उक्तं वर्तते. कश्चन मतभेदः अस्ति इति आशयः, परन्तु कतिपयशब्दस्य पाणिनीयव्याकरणस्य दृष्ट्या परनिपातः, परन्तु प्रयोगान् अनुसृत्य तेषाम् आधारेण पूर्वनिपातः अपि सम्भवति इति अत्र मुख्यरूपेण आशयः. अत्रैव भवतां पुस्तके विद्यमानः 23+200तमः पाठः समाप्तः. भाषापाकः तृतीयः इत्यत्र विद्यमानः 24+200तमः पाठः जयन्ती इति शब्दस्य प्रयोगस्य विषये किञ्चित् स्पष्टीकरोति. तत्र संस्कृतभाषायां जयन्ती इति शब्दः भिन्नेषु अर्थेषु प्रयुज्यते. मेदिनी, कोशे एते सर्वे अर्थाः परिगणिताः सन्ति. जयन्ती वृक्षभिद्गौर्यौ इन्द्रपुत्री पताकयोः. So 4 meanings have been given. वृक्षभिद्, a type of medicinal tree. गौर्यौ, सो तत्र द्विवचनं वृक्षभिद् गौर्यौ इति समस्तपदमस्ति, अतः द्विवचनं. गौरी इत्यस्यपि जयन्ती, मंगला, काली, भद्रकाली, कपालिनी इति श्लोकः प्रायेण सर्वैः ज्ञायते. जयन्ती इति देव्याः अपरं नाम. इन्द्रपुत्री, इन्द्रस्य पुत्री, नो चेत् पताका, ध्वजः इत्यस्य कृते अपि जयन्ती इति शब्दः प्रयुज्यते. औषधी विशेषः इत्यस्य विषये अमरकोशे वनौषधी वर्गे इयं पंक्तिः अस्ति. जया जयन्ती तरकारी नार्देयी वैजयन्तिका. तत्र जयन्ती इति शब्दः विशिष्टस्य शाकस्य नामरूपेण स्वीक्रियते. किञ्च यस्यां रात्रौ श्रीकृष्णः जातः, भगवतः कृष्णस्य जन्म यस्यां रात्रौ अभवत्, श्रावणमासस्य अष्टमी तिथिः, तस्याः रात्रेः नाम अपि जयन्ती इति स्वीक्रियते. हरिवंशे किमुक्तमस्ति? तत्र श्रीकृष्णस्य जन्म कदा अभवत्? अभिजित् नाम नक्षत्रं, जयन्ती नाम शर्वरी, शर्वरी इत्युक्ते रात्रिः, मुहूर्तो विजयो नाम यत्र जातो जनार्दनः. So the nakshatra was Abhijit
The night was called Jayanti and the Muhurta was Vijaya. Tatra Janardanaha Jataha iti Srikrishnaस्य जन्म यस्यां रात्रौ अभवत् तस्याः नाम अपि जयन्ती इति दत्तमस्ति. एतत् सर्वं किमर्थम् उक्तमिति चेत् इदानीन्तनकाले जयन्ती इति शब्दः अस्माभिः जन्मदिनं नो चेत् जन्मोत्सवः इत्यस्मिन् अर्थे प्रयुज्यते. So this is a very popular meaning today. अयम् अर्थः कोशेषु न लभ्यते, कोशेषु न विद्यते. उचितः अस्ति वा इति प्रश्ने कृते शिष्टैः प्रयुज्यते अतः अवश्यम् उचितः अस्ति, परन्तु कोशे नास्ति, प्राचीनैः तादृशः प्रयोगः न कृतः इति आशयः. संस्कृतपञ्चाङ्गे अद्यतनकाले शिष्टैः अपि अवश्यं प्रयुज्यते. नृसिंहजयन्ती इति वदामः, गीताजयन्ती इति वदामः, शङ्करजयन्ती इति वदामः. अतः शिष्टप्रयोगम् अनुसृत्य जन्मदिनं नो चेत् जन्मोत्सवः इत्यस्मिन् अर्थे अपि अस्य शब्दस्य अवश्यं साधुत्वं स्वीक्रियते. तत्र जयं पुण्यं च तनुते जयन्तीं तेन तां विदुः इति किञ्चित् शिष्टवचनमपि स्वीक्रियते. तनुते इत्युक्ते वर्धयति, स्प्रेड्स्. सो जयं तनुते पुण्यं तनुते इति अर्थे जयन्ती इति शब्दः तत्र प्रयुज्यते. अनेन प्रकारेण जयन्ती इति शब्दः बहुषु अर्थेषु भाषायां प्रयुक्तः दृश्यते. तत्र अस्य शब्दस्य व्युत्पत्तिः कथम्? So without vyutpatti, bhashapaka discussion will never be over. So let's spend one last minute on that. जी धातोः शत्रु प्रत्यये कृते, so जयत् इति भवति. तदनन्तरं स्त्रीत्वे ङीप् प्रत्यये कृते जयन्ती. So the one which itself wins or prospers इति जयन्ती इति आशयः. नो चेत् तत्र उणादिपाठे तृ भू वहि वसि भासि साधि गणि मण्डि जि नन्दिभ्यश्च इति सूत्रमस्ति. उणादिपाठस्थमिदं सूत्रम्. अनेन सूत्रेण जी धातोः झच् इति प्रत्ययः क्रियते. सो दिस् इस् एन् उणादि प्रत्यय. झच् इत्यस्य झकारस्य झोन्तः इति सूत्रेण अन्तादेशः भवति. जी प्लस् अन्त सार्वधातुकार्धधातुकयोः इति गुणः, जे प्लस् अन्त एचोयवायावः इति अयादेशः, जय प्लस् अन्त जयन्त स्त्रीत्वे ङीष् जयन्ती. अनेन प्रकारेण जयन्ती इति शब्दः द्वितीयया पद्धत्या अपि सिद्ध्यति. एतादृशम् अस्मिन् पाठे जयन्ती इति शब्दस्य भिन्नाः अर्थाः तथा च अन्ते तस्य शब्दस्य व्युत्पत्तिः अपि पाठिता वर्तते. अत्रैव भवतां पुस्तके विद्यमानः 24,200तमः पाठः समाप्तः.